यशं बहुपुत्रलाभं चतुषं वत्सरं दीर्घमायुः यो वैतां ब्रह्मणो वेद अमृतेनामृताम्बुरीं तस्मै ब्रह्मज ब्रह्माज आयुर्कीर्तिं प्रजान्तुः वागदेनैवैनं प्रणयति ब्राह्मणार्थेन उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिदेवैनं देवता प्रवृद्धरति यावदेवै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्नाः श्रीरङ्गीर्तयेदेधा एव देवता प्रीणाति पर्याप्यानन्दरायाय सर्वस्वमोदिरात्रौ तमः सर्वस्याप्यै सर्वस्य विद्ये सर्वमेव तेनाप्नोति सर्वं जयति पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मिथुने जायते यस्यैवं विदिशोऽग्निहोत्रं जुह्वति यौतेन देवं वेद शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठति लक्ष्मीनारसिंह परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु आरोग्य सिद्धिरस्तु मनोभीष्ट फल सिद्धिरस्तु